व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दरघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य हरिङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रस्य व्याख्यानं वर्तते। पूर्वं काशिका दृष्ट्या एतस्य सूत्रस्य विषये वयं विचारं कुर्मः। अनन्तरं महाभाष्य दृष्ट्या विचारः भवति। हलिङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रे लोपो व्योर्बल् इति सूत्रात् लोपः इत्यस्य अनुवृत्तिः भवति। तदिह लौकिकेन अर्थेन अर्थवत् कर्म साधनं द्रष्टव्यम्। अर्थात लोप शब्दः यः वर्तते लुप्यते असौ लोपः, अर्थात कर्मणि अत्र घञ् प्रत्ययः वर्तते। अर्थः कः भवति एतस्य सूत्रस्य? हलन्तात् ज्ञन्तात् आवन्तात् दीर्घात् परं सु ति सि इत्येतत् अपृक्तं हल लुप्यते। अर्थात हलन्तात् परः यः सु इत्यस्य ति इत्यस्य सि इत्यस्य अपृक्तं हल तस्य लोपः भवति। ज्ञन्तात् दीर्घात् ज्ञन्तात् आवन्तात्, दीर्घात् इति विशेषणं ज्ञन्तस्य आवन्तस्य वर्तते। तेन दीर्घात् ज्ञन्तात् आवन्तात् परं सु इत्येतत् अपृक्तं हल लुप्यते। यद्यपि अत्र हलन्तात् ज्ञन्तात् आवन्तात् दीर्घात् परं सुति सि इत्येतत् अपृक्तं हल लुप्यते इति कथितं वर्तते, किन्तु हलन्तात् एव सु इत्यस्य ति इत्यस्य सि इत्यस्य अपृक्तं हल प्राप्यते। कथं? तत्र ज्ञन्त आवन्त शब्दः यः भवति, ज्ञन्तः शब्दः आवन्तः शब्दः सः प्रातिपदिकं भवति। प्रातिपदिकात् सिप् प्रत्ययस्य तिप् प्रत्ययस्य विधानं भवितुमर्हति इति कृत्वा तत्र एतस्य प्रवृत्तिरेव नास्ति। अतः स्त्रीलिङ्गकः यः दीर्घज्ञन्तः दीर्घ आवन्तः शब्दः तस्मात् परस्य सु इत्येतस्य अपृक्तस्य हलः लोपः भवति। किन्तु हलन्तः धातुः अपि भवति, प्रातिपदिकम् अपि भवति। इति कृत्वा हलन्तात् प्रातिपदिकात् परस्य सु इत्येतस्य अपृक्तस्य हलः लोपः भवति। हलन्तः यः धातुः तस्मात् परस्य ति इत्यस्य सि इत्यस्य अपृक्तस्य हलः लोपः भवति। एवं एतस्य स्वरूपं ज्ञातव्यं वर्तते। अतएव अत्र उच्यते प्रयोगः हलन्तात् सुलोपः, यथा राजा तक्षा उखाश्रत पर्णत्वत्। अत्र राजन् इति शब्दः, तक्षन् इति शब्दः, उखाश्रत शब्दः, पर्णत्वत् शब्दः।
अत्र हलङ्ग्याभ्यो दीर्घा श्रुतिस्य पृक्तं हल अत्र हलन्तात् परस्य अपृक्त संज्ञकस्य सु इत्यस्य सकारस्य लोपः भवति इति एतानि उदाहरणानि अत्र दत्तानि। एवं दीर्घज्ञन्तः यः शब्दः यथा कुमारी इति गौरी इति सार्गरवि इति तस्मात् परस्य सु इत्येतस्य अपृक्तस्य हलः लोपः भवति। एवं आवन्तः दीर्घः शब्दः यथा खट्वा इति बहुराजा इति कारिषगन्ध्या इति अत्रापि सु इत्येतस्य अपृक्तस्य हलः लोपः भवति। हलन्तादेव ति लोपः सिलोपस्य यथा पूर्वमस्माभिः कथितमासीत् यत् हलन्तादेव परस्य ति इत्येतस्य अपृक्तस्य हलः सि इत्येतस्य अपृक्तस्य हलः लोपः भवति। तत्र उदाहरणं दीयते यथा तिलोपः तावत् अविभर भवान् अभी अत्र भ्री धातुः वर्तते विभर्ति इति रूपं तस्य भवति। लङ् लकारे अविभर्त इत्यवस्थायां हल अत्र रेफा भवति। तस्मात् परस्य ति घटकस्ति इति अपृक्तस्य हलः तकारस्य लोपः भवति तेन अभिभर भवति। रेफे करते अभिभः इति जायते। अत्र यतो हि पूर्वं तत्पश्चात् भवान् इति शब्दः वर्तते अतः अत्र रेफः एव भवति खरिपर्याभावात् विसर्गाभावः। अतएव अत्र दत्तं भ्रियोः लङ् इत्यपि श्लौ भ्रियामिति इत्यभ्यासस्य इत्त्वम् एवं अजागर भवान् जागृ निद्राक्षय इति धातुः तत्रैव अत्रापि तत्र लङ् लकारस्य रूपं वर्तते अजाग्री तो इति भवति। ग्री घटकस्य ऋकारस्य गुणे अजागर्त इति तकारस्य लोपे हलयाद् लोपे अजागः इति भवति। भवान् इत्यस्य अजागर भवान् एवमेव सि लोपस्य विषये यदा अत्र भिदिर्द्वैधीकरणे छिदिर्द्वैधीकरणे धातु भिनत्ति इति भवति छिनत्ति इति भवति। अत्रैव यदा लङ् लकारः अच्छिनत् अत्र अच्छिनत् त इति भवति। अच्छिनत् त अभिनत ता अथवा अभिनत सा अच्छिनत सा अत्र तकारस्य सकारस्य उभय तत्र अपृक्तस्य हल ति घटकस्ति इति इत्येतस्य अपृक्तस्य हल सि इत्येतस्य अपृक्तस्य हल लोपे कृते सति अभिनत अभिनदि भवति दकारस्य ऋत्वादिकारे सति अभिनः अच्छिनः इति जायते। अत्र दस्य रेफः आदेशः भवति। अत्र प्रश्नः भवति हलङ्याभ्यः इति किम्? अर्थात् अत्र हलन्तात् परस्य ज्ञन्तात् परस्य आवन्तात् परस्य सूतिसि इत्येतत् अपृक्तं हल लुप्यते इति कथनस्य का आवश्यकता? सूतिसि इत्येतत् अपृक्तं हल लुप्यते इत्येव स्यात्। तदा उच्यते ग्रामणीः सेनानीः अत्र न स्यात्। अत्र ग्रामणी अत्र सेनानी इत्यत्र ग्रामं नयति सेनां नयति इति विग्रहे क्युपि प्रतिकृत्ये णी धातोः क्युप् प्रत्यये सति ग्रामणी सेनानी इति भवति। अत्र यद्यपि दीर्घः वर्तते ईकारो वर्तते किन्तु अयं शब्दः ज्ञन्तः नास्ति। एवं दीर्घात् इति किम्? तत्र उच्यते निष्कौशाम्बी। अत्र कौशाम्बी इति शब्दः ज्ञन्तः वर्तते किन्तु निर्गतः कौशाम्ब्याः इति निष्कौशाम्बी। अत्र ह्रस्वः वर्तते। फलतः अत्र यद्यपि अयं निष्कौशाम्बी इति शब्दः ज्ञन्तः वर्तते किन्तु दीर्घः नास्ति
अतएव अत्र सिद्धान्तकौमुद्यां दीर्घो ज्ञापो तदन्ताच्च परं श्रुतिः इत्यतः अपृक्तं हल्लुप्यते इति उक्तं वर्तते। हलन्तात् परं दीर्घो यौ ज्ञापो तदन्ताच्च परं श्रुतिः इत्येतत् अपृक्तं हल्लुप्यते इति तत्र कथितं वर्तते। अतएव अत्र यद्यपि निष्कौशाम्बि इत्यत्र यन्तत्वं वर्तते, अधिखट्वः इत्यत्र आवन्तत्वं वर्तते, किन्तु आवन्तः शब्दः अधिखट्वः, यन्तः शब्दः निष्कौशाम्बिः, दीर्घान्तः नास्ति इति कृत्वा तस्य अत्र हल्यादिसूत्रस्य प्रवृत्तिरः भवति। सूतिसि इति किम्? सूतिसि इत्येतत् अपृक्तं हल्लिप्यते। अत्र अभैत् सीत्, अभैत् सीत् इत्यत्र भिद धातु लुङ् लकारः, तिप् प्रत्ययः, अडागमः, अभिद ति इति भवति कारस्य संज्ञां तकारः। अत्र ति इत्यस्य सार्वधातुक संज्ञां जातायां शपः प्राप्ति शपं प्रबाध्य चिलिलुङ् इति चिलि इति चिलेसित् इति सिच् इति भवति। अत्र वृद्धौ सत्याम् अभैत् स त इति भवति। अत्र ईत्वे सति अभैत् सीत् इति भवति। अत्र तकारः वर्तते अभैत् इति हल्, किन्तु तस्मात् परः यः सकारः अपृक्तसंज्ञकः सुअस्ति, किन्तु सि इत्यस्य अपृक्तसंज्ञकः सकारः नास्ति, अपितु सिच् घटकस्य सकारस्य अत्र सकारः वर्तते। अतः सि इत्यस्य अपृक्तस्य हलः अभावात् एतस्य सकारस्य लोपः न भवति। अभैत्सि इपा सहचरितस्य सि शब्दस्य ग्रहणात् सिचः ग्रहणो न भवति। कथमिति? सहचरिता सहचरितयोः सहचरितस्य ग्रहणम् इति परिभाषा वर्तते। यद्यपि अत्र सि वर्तते, किन्तु सिपः सि ग्रहणं करणीयं। कथं? तिपः सह पठितत्वात्। अतः सहचरिता सहचरितयोः सहचरितस्य ग्रहणं भवति। सहचरितः कः वर्तते? सिप् घटकः सकारः वर्तते, सिप् इति सि वर्तते। असचरितः किं वर्तते? सिच् घटकः सकारः वर्तते। अतः सिप् घटकस्य सकारस्य ग्रहणं करणीयं, न तु सिच् घटकस्य सकारस्य, अतः अत्र दोषः न भवति। अपृक्तम् इति किं? भिनत्ति छिनत्ति। यद्यपि अत्र तकारः वर्तते, किन्तु अपृक्तसंज्ञकः नास्ति इति कृत्वा अत्र न प्रवर्तते सूत्रम्। हलिति किम्? अत्र हलि हलः परस्य लोपः भवति। हलि इति किम्? हलि इति ग्रहणं किमर्थम् इत्यर्थः। हलन्तात् परं दीर्घो तदन्ताच् परं श्रुतिः इत्येतत् अपृक्तं हल्लुप्यते। तत्र विभेद चिच्छेद। अत्र हल ग्रहणं किमर्थं वर्तते? विभेद चिच्छेद इत्युक्तं वर्तते। किं तात्पर्यम् एतस्य? विभेद इत्यत्र विपूर्वक क्षमतां भिद धातोः लिट् लकारे भिद भिद विभिद विभेद इति रूपं जायते। यद्यपि अत्र णलः अकारः अपृक्तसंज्ञकः भवति, किन्तु सः हल नास्ति, अच्छ वर्तते। एवं चिच्छेद इत्यत्रापि। अतः अत्र हलः लोपः भवति। सूतिसि इत्येतत् अपृक्तं हल लुप्यते। द्वितीय हल ग्रहणस्य विषये अत्र चिन्तनं, प्रथम हल ग्रहणस्य विषये चिन्तनं नास्ति। द्वितीय हल ग्रहणं किमर्थं तद्विषयात् अत्र किमर्थं हलन्तात् हलिति किम्? हलिति किमर्थात्? अपृक्तं हल लुप्यते, अर्थात् हलङ्ग्याभ्यो दीर्घास्तुतस्य पृक्तं हल इत्यत्र द्वितीय हल ग्रहणस्य प्रयोजनं किमस्ति तत् उक्तं वर्तते। विभेद चिच्छेद इत्यत्र विभेद अत्र यः ळलः अकारः वर्तते, ळलः अकारः वर्तते,
तस्य अकारस्य अपृक्तत्वं तु अस्ति, किन्तु तत्र अच्त्वं वर्तते न तु हल्त्वम्, अतः तत्र दोषः न भवति हलग्रहणात्। पुनः अत्र उक्तं वर्तते अथ किमर्थं हलन्तात् सूतीसीनां लोपो विधीयते, अर्थात प्रथम हलग्रहणस्य किं प्रयोजनं वर्तते सूत्रे, हल याभ्यो इत्यत्र हल यः वर्तते। तदा उच्यते अथ किमर्थं हलन्तात् सूतीसीनां लोपः विधीयते, संयोगान्त लोपेनैव सिद्धम्, अर्थात अत्र संयोगान्त लोपः स्यात्, संयोगान्तस्य लोपः इति सूत्रेणैव, यतोहि तत्र यः सु इत्यस्य सकारः, ति इत्यस्य तकारः, सिप् इत्यस्य सकारः यः पृक्तसंज्ञकः वर्तते, सः तत्र संयोगान्तस्य अन्ते, संयोगस्य अन्ते भवति। तो संयोगान्तस्य लोपः इति सूत्रेणैव अत्र लोपः स्यात्। किमर्थम् अत्र हलग्रहणं कृतं वर्तते इति प्रश्नः जायते। संयोगात् लोपेनैव सिद्धम्, भाष्य तत्र प्रतिपादयति ग्रन्थकारः न सिद्ध्यति। कुत्र? यथा राजन् इत्यत्र, तक्षण इत्यत्र, अत्र तक्षण सा राजन स इत्यत्र संयोगान्त लोपस्य असिद्धत्वात् न लोपः न स्यात्, अत्र संयोगान्त लोपस्य असिद्धता स्यात्। तो संयोगान्त लोपस्य असिद्धत्वात् न लोपः न स्यात्। कथम्? यतोहि अत्र न लोप विधायकं शास्त्रं किमस्ति, संयोगान्त लोपस्य विषयस्तु चिन्तितमेव वर्तते। तत्र संयोगान्तस्य लोपः इति यत् सूत्रं वर्तते, तत् सूत्रम् अष्टमाध्यायस्य द्वितीयपादस्य 23तमं सूत्रं वर्तते। एवं न लोपः प्रातिपदिकान्तस्य इति यत् सूत्रं वर्तते, तत् सूत्रं तावत् कुत्रत्यं वर्तते तावत् विचारयामः। तत् सूत्रं हि अत्र कथयामः। तत्सूत्रं वर्तते तावत् अष्टमाध्यायस्य द्वितीयपादस्य 7मं सूत्रं वर्तते। तत्र पूर्वत्रिपादिशास्त्रं न लोपः प्रातिपदिकान्तस्य इति, परत्रिपादिशास्त्रं संयोगान्तस्य लोपः इति। अतः अत्र पूर्वं प्रति परं शास्त्रम् असिद्धम् इति रीत्या अत्र न लोप विधान समये संयोगान्तस्य लोपस्य असिद्धत्वात् अत्र न लोपः न स्यात् राजा इत्यत्र तक्षा इत्यत्र। अतः अत्र किं करणीयम्? हलज्ञाभ्यो दीर्घासुतिस् पृक्तं हल इति सूत्रे प्रथमं हल ग्रहणं करणीयम्। उखास्रत् परणाध्वत इत्यत्र अपदान्तात्
दत्वं च न स्यात् यदा संयोगान्त लोपः क्रियते। एवं अभिनः इत्यत्र अतोरोर प्लुताद प्लुते इत्युक्तं न स्यात् अपदान्तत्वात्। एवं अभिभर्भवान् इत्यत्र रात्सस्य इति नियमात् लोपः एव न स्यात् संयोगान्तस्य लोपः या भवति स न स्यात्। एतेषु दोषेषु सत्सु तान् दोषान् निवारणार्थम् अत्र प्रथमं हल ग्रहणं कृतं वर्तते। हलज्ञाभ्यो दीर्घासुति स्मृतं हल इति प्रतिपादितवान्। काशिकाकार संयोगान्तस्य लोपे हि न लोपादिर्न सिद्ध्यति रातु ते नैव लोपः स्यात् हलस्तस्मात् विधीयते इति कारिका पठिता वर्तते अत्र काशिकाकारेण। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्ये कीदृशः विचारः अत्र आगतः। यद्यपि भाष्यस्यैव संक्षेपरूपेण विवेचनं काशिकाकारेण विधीयते, तथापि भाष्यग्रन्थे किञ्चित् अधिकमपि भवति इति कृत्वा विचार्यते। भाष्यकारः कथयति यदि पुनः अयम् अपृक्तलोपः संयोगान्तलोपः विज्ञायेत, अर्थात् तत्र अनेन सूत्रेण लोपः एव न भवतु। सर्वत्र संयोगान्तः लोपः इति सूत्रेण एव लोपः स्यात्। किमर्थम् एतत् सूत्रम् इति प्रश्नः। विशेषतः हलन्तात्पर इति विषये वर्तते, न तु सम्पूर्णसूत्रस्य विषये वर्तते। यतो दीर्घात् परस्य, दीर्घात् आवन्तात् परस्य, दीर्घात् यन्तात् परस्य तु सु इत्यस्य प्रयुक्तस्य हलः विषये तु चिन्तनं भवितुमर्हति, किन्तु हलन्तात् परस्य सु इत्येतस्य प्रयुक्तस्य हलः अथवा ति इत्येतस्य सि इत्येतस्य प्रयुक्तस्य हलः लोपः संयोगान्त लोपः इति सूत्रेणैव स्यात्। तत्र प्रथमं हलग्रहणं किमर्थम् इति विषये प्रश्नः वर्तते। अत्र अतएव प्रश्नस्य उपरि अत्र विचारः भवति, किं कृतं भवति। उच्यते द्विहलपृक्तग्रहणं तिस्योश्च ग्रहणं न कर्तव्यं भवति। अत्र द्विहल अपृक्तग्रहणं तिस्योश्च ग्रहणम् अत्र कर्तव्यं न भविष्यति यदा भवान् संयोगान्तस्य लोपः इति सूत्रेण कार्यं करिष्यति। अतः एतत् सूत्रस्य प्रयोजनं वर्तते। तादृशसूत्र प्रयोजन विषये वार्तिककारः कथयति हलन्तात् अपृक्तलोपः संयोगान्तलोपश्चेत् न लोपाभावः यथा पचन इति। अर्थात हलन्तात् अपृक्तस्य हलः लोपः भवति या हलन्तात् परस्य अपृक्त लोपः भवति। संयोगान्त लोपश्चेत् तत्र संयोगान्त लोपः भवान् करोति तर्हि न लोपाभावः राजा तक्ष इत्यत्र न लोपस्य अभावः स्यात्। कथं स्यात्? संयोगान्त लोपस्य सिद्धत्वात् न लोपः न प्राप्नोति इति काशिका ग्रंथ समय ग्रंथ व्याख्यान समय तस्य विवेचनम् अस्माभिः विहितम्। अत्र अग्रे विचारः वर्तते यथा पचन इति यजन इति। अत्र पचन इत्यत्र यजन इत्यत्र संयोगान्त लोपस्य असिद्धत्वात् न लोपः न भवति। यथा पचन्त इति भवति तकारस्य संयोगान्त लोपः भवति, तस्य असिद्धत्वात् नकारस्य लोपने अतएव पचन पचन्तौ पचन्तः इति पचन इति रूपं भवति। यतो यत्र पच धातोः शत्रि प्रत्ययः पच अत इति भवति। शत्रि प्रत्ययस्य शित्वा सार्वधातुक संज्ञायां जातायां पुनः शप् प्रत्ययः पच अत इति भवति। तत्र अतोगुणित पररूपे सति पचत इति भवति। अत्र प्रातिपदिक संज्ञायां जातायां सुविभक्तौ अत्र
पुंक्त्यां सर्वनामस्थाने च धातोः इत्यत्रेण अत्र नुमागमे पचन्त इति रूपं भवति। पचन्त स इत्यस्य संयोगान्तलोपे तथा हल्ङ्यादिलोपे पचन्त इत्यत्र तकारस्य संयोगान्तलोपे पचन इति रूपं जायते। पुनः नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नलोपस्य आपत्तिर्न भवति। कथमिति? नलोपदृष्ट्या संयोगान्तलोपस्य असिद्धत्वात्। तदेव स्मारयति भाष्यकारः। यथा पचन इति तद यथा पचन यजन इत्यत्र संयोगान्तलोपस्य असिद्धत्वात् नलोपः न भवति, तथैव राजन इत्यत्रापि न स्यात् इति ध्येयम्। तदा उच्यते अत्र दोषः नास्ति, नैष दोषः। कथं दोषः नास्ति? आचार्य प्रवृत्तिर्ज्ञापयति सिद्धः संयोगान्तलोपो न लोपे यदायां नङि सम्बुद्ध्यो इति सम्बुद्धौ प्रतिषेधं शास्ति। अत्र भाष्यकारः कथयति यः दोषः संयोगान्तलोपस्य असिद्धत्वात् तत्र न लोपः न भविष्यति इति भवतः यत् कथनं वर्तते, यश्च दोषः भवता दत्तः वर्तते स दोषः न भवति। कथम्? आचार्यप्रवृत्ति तत्र ज्ञाप्यते यत् न लोप विषये संयोगान्तलोपः सिद्धः भवति। कायं भूतं ज्ञापयति? उच्यते नङि सम्बुद्ध्योः इति सूत्रं ज्ञापयति। कुत्र विषये? सम्बुद्धि विषये। सम्बुद्धि विषये अत्र हे राजन स इत्यवस्थायाम् अत्र सकारस्य लोपे हे राजन इत्यत्र नकारस्य अत्र लोपः प्रातिपदिक सूत्रेण नकार लोपः प्राप्नोति। तस्य निषेधं नङि सम्बुद्ध्यो इति सूत्रं विदधाति। पश्यतु तावत् अत्र हे राजन स इत्यत्र सकारस्य लोपः हल्ङ्याभ्यो दीर्घास्य कृतं हल् इति सूत्रेण भवति। नकारस्य संयोगान्तलोपस्य प्राप्तिर्भवत् आयाति, तस्य बाधकम् एतत् सूत्रं नङि सम्बुद्ध्यो इति भवति। अतएव सम्बुद्धिग्रहणं कृतं वर्तते। किन्तु यदा हे राजन स इत्यत्र सकारस्य हल्ङ्यादिलोपः न क्रियते, संयोगान्तलोपः क्रियते। तो संयोगान्तलोपे सति अत्र हे राजन इति नकारस्य न लोपस्य यदा प्राप्ति स्यात् तदा संयोगान्तस्य लोपस्य असिद्धत्वात् अत्र नकार लोपः न स्यात्। तद्वारणाय नङि सम्बुद्धि इति सूत्रे यत् सम्बुद्धिग्रहणं कृतं वर्तते तद् व्यर्थं स्यात्। तदेव सम्बुद्धिग्रहणं व्यर्थीभूय कल्पयति यत् न लोप विषये संयोगान्तलोपस्य असिद्धत्वं न भवति इति कल्पयति। इत्थं भाष्यकारः अत्र प्रतिपादयति। तदा उच्यते यदा एवं भूतं भवान् कल्पयति तर्हि पच धातोः यज धातुः यदा शत्रुप्रत्ययः शत्रुप्रत्यये सति पचन यजन इत्यत्रापि नकारस्य लोपस्य विषये संयोगान्त लोपस्य असिद्धत्वाभावः तत्रापि लोपः स्यात्। तेन पच यज इति रूपं स्यात्, न तु पचन यजन इति। तदा उच्यते तुल्यजातीयस्य ज्ञापकं भवति। ज्ञापकं तुल्यजातीयस्य भवति। प्रश्नः भवति कः तुल्यजातीयः? उच्यते यः सम्बुद्धौ अनन्तरः वर्तते। सम्बुद्धि परे यः व्यवहित पूर्वः वर्तते तस्य विषये असिद्धत्वम्, तदा तत्र दोषः भवति। अत्र तु सम्बुद्धिर्नास्ति, अतः अत्र दोषः न भवति। तुल्यजातीयस्य ज्ञापकः भवति। अर्थात् तत्र ज्ञापकस्य स्वरूपम् इत्थं स्यात् यत् सम्बुद्धि विषयक सम्बुद्धस्य यत्र संयोगान्तलोपः
सह संयोगांत लोपः न लोप विषये न सिद्धः। तो संबुद्ध्य वयव सकार लोप संयोगांत लोपस्य तत्र असिद्धत्वं न लोप विषये न भवति। अतएव तत्र हे राजन, हे तक्षण इत्यादि रूपाणि भवन्ति। अत्रापि हे पचन, हे यजन इति स्यात्। किंतु अतः सामान्य रूपेण ज्ञापकता एतस्य नास्ति, अपि तु विशेष रूपेण ज्ञापकता वर्तते केवलं संबुद्धि विषये एव। अतः पचन यजन इत्यत्र न दोषः इति कश्चन एवं भूतं भाष्यकारः एव प्रतिपादितवान्। एवं प्रतिपादितवान्। अत्र उद्योतकारस्यापि कश्चन विचारः वर्तते। अत्र भाष्ये संयोगांत लोपो न लोप इति, संयोगांत सिद्धा संयोगांत लोपो न लोपे इति यदयं नङि संबुद्धे इति संबुद्धो प्रतिषेधं शास्ति इति प्रतीकमादाय नागेशः कथयति न च राजैधते चक्रत्र राजाच्छत्रम् इत्यादौ वृद्धियण तुगादिकं न स्यात्। राजैधते अत्र राजा एधते, अत्र वृद्धि न स्यात्। चक्री अत्र यण न स्यात्। एवं राजाच्छत्रम् अत्र तुगागमः न स्यात्। कथं? संयोगांत लोपस्य असिद्धत्वात् इति वाच्यम्। तदा अत्र उच्यते न लोप विषये सामान्यतः सिद्धत्व ज्ञापनेन अदोषात्। न लोप विषये सामान्यतः सिद्धत्व ज्ञापनेन अदोषः। अचाका राज्यम इत्यादीनां तु अनभिधानमेव। अचाका राज्यम अत्र अचाका इति यद् वर्तते तस्य अभिधानं वर्तते। अचाका इति तत्स्वरूपं किमस्ति? अत्र क्री धातोः यङ् लुकि लङि अचाकर्त इति भवति। तत्र तकारस्य संयोगात् लोपस्य असिद्धत्वात् रोरि इति सूत्रेण रेफस्य लोपे ढलोपे इति दीर्घोणः इति अत्र न प्राप्नुयात्। तथा च अचाका राज्यम् इति भवति इति तस्य तात्पर्यं वर्तते। किन्तु एवं भूताः प्रयोगाः तत्र न दृश्यन्ते कुत्रापि। भवतः दोषदानाय यः प्रयोगः अत्र रचितः स स्वकल्पितः वर्तते। अतः अनविधानात् एतत् एवं इमं प्रयोगमादाय अत्र दोषं दातुं नैव शक्यते इति प्रतिपादितवान् अत्र उद्योतकारः। अत्र यत् कथनं वर्तते यः संबुद्धावनन्तर इत्यत्र पचन इत्यत्र नकारः तकारेण व्यवहितः इति प्रदीपग्रन्थः वर्तते। एतस्मिन् प्रदीपग्रन्थेपि अत्र व्याख्याति उद्योतकारः यः संबुद्धौ अनन्तरः इति भाष्येण विभक्त संयोगांत लोपे उपलक्ष्यते। विभक्त संयोगांत लोपः उपलक्ष्यते। संबुद्धौ वा नपुंसकानां नलोपो वाचः इति सत्वेन हे ब्रह्मन् इति नपुंसके स्वमोर्लुकि नलोप निषेधार्थं तत् आवश्यकम् इति वाच्यम्। तदा उच्यते तच्च विभाषार्थम् आवश्यकम्। एवं रूपेण एतस्य प्रतिपादनं वर्तते। साम्प्रतं वयं भाष्य दृष्ट्या यः विचारः सञ्जातः यः संबुद्धौ अनन्तरः तुल्यजातीयः वर्तते तत्र निषेधः प्रवर्तते, सर्वत्र न प्रवर्तते। तेन पचन इत्यत्र यजन इत्यत्र दोषः न भवति इति प्रतिपादितवान् भाष्यकारः। तद्विषये अत्र भाष्यकारः एतस्य सूत्रस्य प्रयोजनं यच्छन् कथयति वस्वादिषु दत्वं संयोगादि लोप बलीयस्त्वात्। अर्थात वस्वादिषु दत्वं च न सिद्ध्यति। वसुस्वंशनुहां इति वस्वादिषु दत्वं न सिद्ध्यति। मुखास्रत् वर्णध्वत्
अत्र दत्तं न स्यात्। किं कारणं? संयोगादिलोपबलीयस्त्वात्। अत्र संयोगान्तलोपः स्यात्। संयोगान्तलोपात् संयोगादिलोपो बलीयान्, संयोगान्तलोपात् संयोगादिलोपः बलीयान् भवति। अतः अत्र न भविष्यति। अतः एतत् सूत्रम् आवश्यकम् इत्यर्थः। उखास्रत् इति विषये अस्ति, उखास्रसस्स इति स्थितिः वर्तते। अत्र संयोगान्तस्य लोपः प्राप्नोति। संयोगान्तलोपं बाधात् बाधित्वा संयोगादिलोपः अत्र प्राप्नोति। यतो हि परोपि हि अपवादः वचनप्रामाण्यात् उत्सर्गे कर्तव्ये असिद्धः न भवति। तो संयोगादिलोपे च कृते संयोगाभावात् संयोगान्तलोपाभावः, अत्र संयोगलोपः न भवति। ततः विभक्ति सकारः स्रंसतेरवयः न भवति। अतः तत्र दत्तं न प्राप्नोति इति तात्पर्यं वर्तते। अग्रे तावत् कथयति यथा कूटतडिति, तद्यथा कूटतट्, काष्ठतट्, कूटतट्, काष्ठतट् इत्यत्र संयोगान्तलोपात् संयोगादिलोपः बलीयान् भवति। अत्र काष्ठतट् कूटतट् इत्यस्य किं तात्पर्यम्? तो कूटं तक्षति, काष्ठं तक्षति इति काष्ठतट्, कूटतट्। अत्र काष्ठं तक्षति, कूटं तक्षति। अत्र क्युप्च इति सूत्रेण क्युप् प्रत्ययः तक्ष इत्यत्र काशं क्ष इति भवति। संयोगान्तलोपः भवति अत्र षकारस्य। तेन काष्ठ तत्र कष क्षयते। पूर्वम् अत्र ष वर्तते, अनन्तरं क इति वर्तते। क इत्यस्य लोपः भवति। तो काष्ठतश् इति भवति। तत्र जस्त्वेन डकारः भवति। षकारस्य जस्त्वेन डकारः। जलां जस्वन्ति इति न जत्र जस्त्वं स्यात्। तो षकारस्य स्थाने अत्र किं भवति? डकारः भवति। यतो हि षकारः तत्र विवारश्वासघोष महाप्राण प्रयत्नकः अत्र षकारः वर्तते। तादृशः एव अत्र जश् डकारः भवति। तत्र डकारः एव। तो तेन अत्र कार्यं जायते। अतः अस्थानिवद्भावात् भवति। तत्र एवं तु न करणीयम्। अस्थानित्वस्य, यतो हि यत् स्थानम् अत्र वर्तते षकारस्य, तादृशं स्थानं डकारस्य वर्तते। तत्र विवारश्वास अघोष महाप्राण प्रयत्निति आदा यदा उच्यते तत्र डकारस्य अल्पप्राणत्वात् तत्र विधानो न भवितुमर्हति। अतः अत्र एवमेव कल्पनीयं यत् स्थानम् अत्र वर्तते षकारस्य, तादृशमेव स्थानं जसि डकारस्य वर्तते, डकारादेशः भवति। चर्तयति। अत्र कूटतट् काष्ठतट् इति भवति। अत्र संयोगादिलोपे कृते तत्र षस्य जस्त्वं डकारः। अत्र स्को संयोगाद्योरन्ते च इति सूत्रेण अत्र ककारस्य संयोगादिलोपः भवति। एवं कूटतट् काष्ठतट् इत्यत्र संयोगान्तलोपात् संयोगादिलोपः, अर्थात् संयोगान्तस्य लोपः इति सूत्रेण संयोगान्तलोपः प्राप्नोति। स्को संयोगाद्योरन्ते च इति सूत्रेण संयोगादिलोपः प्राप्नोति। संयोगादिलोपः बलवान् भवति। अतः काष्ठतक्ष कूटतक्ष इत्यत्र ककारस्य संयोगादेः ककारस्य लोपः भवति। षकारस्य जस्त्वादिकारे सति कूटतट् काष्ठतट् इति रूपं जायते। अग्रे तावत् उच्यते ननु च दत्ते कृते न भविष्यति। अर्थात् यदा दकारस्वरूपं स्यात् तदपि एतत् कार्यं न भवितुमर्हति। तदा उच्यते असिद्धं दत्वं, तस्य असिद्धत्वात् प्राप्नोति। अत्र दकारः यदा असिद्धः भवति तदा तस्य सिद्धत्वात् प्राप्नोति। सिद्धकाण्डे पठितं वस्वादिषु दत्तं स्वौ दीर्घत्वे इति।
सिद्धकांडे पठितम वस्वादिषु दत्तम सौ दीर्घत्व, अर्थात तत्र सौ दीर्घत्व ग्रहणं न करिष्यते। वस्वादिषु दत्तम तो सिद्धमित्य, अर्थात वसुस्रं शुद्धं स्वरणाब्दा इति न दत्तम तो स्यादेव। एवमपि अपदान्तत्वात् न प्राप्नोति, यत्र अपदान्तत्वं भवति, यदा यत्र सकारस्य लोपः लिङ्गादि लोपः न भवति तस्य विषयं एतत् चिन्तनं वर्तते। अथ सौऽपि पदं भवति, अर्थात सुपरि इति पदं भवति। कथं तक्षा राजा तक्षा नलोपे कृते विभक्ते श्रवणं प्राप्नोति, तदा उच्यते सैषा उभयतः पाशा रज्जुर्भवति। किं तात्पर्यम् एतस्य? स्पर्श बाधन स्पर्शनयोः इति बहुवादिकः धातुः, स्पर्श इति धातुः। उभयतः पाशा रज्जुर्भवति, अर्थात किं तात्पर्यम्? स्पर्श ग्रहण श्लेषणयोः इति चौरादिकस्य वा एतत् रूपं पाशा इति रूपं भवति, उभयतः पाशा रज्जुर्भवति। अतः एतद्विषये अत्र किं विवेचनमस्ति तावत् विचारणीयं वर्तते। अत्र कथितं वर्तते यत् सु इति परेपि पदत्वं भवति। राजा तक्षेत्र लोके कृते विभक्ते श्रवणं प्राप्नोति तदा तो सैषा उभयतः पाशा रज्जुर्भवति, अर्थात यत्र कार्यं करणीयं तत्र तस्य स्वरूपं जायते। उभयतः पाशः श्लेषः बाधकत्वं स्पर्शो वा यस्याः सा रज्जुः। यथा काचित् रज्जुः पूर्वापरकोटि स्पृशति तथा अयं दोषः सौ पदत्वे अपदत्वे च निवर्तते इति तात्पर्यं वर्तते। अग्रे तावत् भाष्यकारः कथयति रात्तलोपे नियमवचनात्, रात्तस्य लोपः वक्तव्यः। अविभर भवान् अजागर भवान्, अत्र रात्सस्य इत्यत्र रात्परस्य सकारस्यैव लोपः भवति, तकारस्य लोपः न स्यात्। तो अभिभर भवान् अजागर भवान् इत्यस्य सिद्धि न स्यात्। किं पुनः कारणं सिद्ध्यति? नियम वचना रात्सस्य इति नियम वर्तते, अर्थात रेफात् परसंयोगान्त लोपश्चेत् तर्हि सकारस्यैव लोपः भवति, तेन तकारस्य लोपः न स्यात्। उच्यते नैष दोषः रात्तस्य इत्यत्र तकारोऽपि निर्दिश्यते, अर्थात रातत्तस्य रेफात् परस्य तकार सकारस्य लोपः भवति इति कल्प्यते, तेन तकारस्यापि लोपः स्यात् यथा सकारस्य भवति। नैष दोषः रात्सस्य इति तकारोऽपि निर्दिश्यते, अर्थात तकारद्वयं तत्र, एकः तकारः तत्र पंचमी विभक्ते, अपरः तत्र सकारेण युक्तः। तो रात्परस्य संयोगान्त लोपश्चेत् तर्हि तकार सकारयोरेव इति नियमः स्यात्, तर्हि अत्र दोषः न भवेत्। उच्यते यद्येवं कीर्तयते अप्रत्ययः कीः इति प्राप्नोति कीर्त इति चेष्यते, अत्रापि तकारस्य लोपः स्यात्। तदा उच्यते यथा लक्षणम् अप्रयुक्ते, अर्थात लोके प्रयुक्तानाम् इदम् अन्वाख्यानं न प्रयुक्तानाम् इति अस्माकं सिद्धान्तः वैयाकरणानां। तो यादृशः प्रयोगः लोके भवति तादृशमेव लक्षणस्य स्वरूपं कल्पनीयम्, अर्थात केवलं सकारस्यैव लोपः भवति न तु तकारस्य लोपः भवति। इति कृत्वा तकार लोपाय एतत् सूत्रं करणीयम् इति विचारः। रोरुत्वञ्च रोश्च उत्तम वक्तव्यम्, अभिनोच अच्छिनोत्र अभिनोत्र अच्छिनोत्र अत्र संयोगान्त लोपस्य सिद्धत्वात् ततो रोरप्लुतादप्लुति इति उत्तम न प्राप्नोति। अतएव अत्र संयोगान्त लोपे यदा क्षम्यताम् तद् यदा हलङ्यादि लोपः क्रियते तदा तस्य पदत्वमादाय तत्र उत्तमं भवति। न वा संयोगान्त लोपस्य उत्ते असिद्धत्वं न वा वक्तव्यं। किं कारणं? संयोगान्त लोपस्य उत्ते सिद्धत्वात्। संयोगान्त लोपस्य उत्त विषये सिद्धत्वं भवति, संयोगान्त लोपः उत्ते सिद्धः भवति। प्रमाणं किं वर्तते? यथवा हरिवो मे दिनम्, अत्र हरिवो मे दिनम्, अत्र हरिवो इत्यत्र हरिवस् इति वर्तते, सकारस्य उत्ते हरिवो इति भवति। तथा हरिवो मे दिनं
त्वा इत्यत्र संयोगांत लोपे उत्ते सिद्ध भवति तदा उच्यते सएव तर्हि दोषः सैषा हुए तत्पाश सैव दोषः वर्तते तस्मात् अशक्यः अप्रयुक्तलोपः संयोगान्तलोपः विज्ञातुम् अर्थात संयोगान्तलोपेन अप्रयुक्तलोपः अत्र स्वीकरणीयः इति न भवितुमर्हति न चेत् विज्ञायते द्विहल अप्रयुक्तग्रहणं तिस्योश्च ग्रहणं कर्तव्यमेव एवं रूपेण एतस्य सूत्रस्य सम्यक्तया व्याख्यानं भगवता भाष्यकारेण विहितं भाष्यग्रन्थस्य च विषये विचारः कैयटस्यापि तथैव एवं उद्योतकारस्यापि तथैव श्लाघनीयं वर्तते तो एवं एतस्य व्याख्यानं सम्पद्यते अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।